अस्तु अस्तु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्ति समन्वितम्। शान्ति शान्ति। एवम्। अस्माकं विषयः इदानीं किं चलति एकक्षणं वयं समासभेद विस्तरः इति विषयम् अस्माकं चलति स्म। तत्र एवमस्ति गतवारे पंचमी तत्पुरुषपर्यन्तम् कृतं। अस्माकं विषयः समाप्तः इति मन्ये। सत्यं। शतात् परे इति परशताः इति पर्यन्तम् अस्माकं विषयः आगतः समासभेदविस्तरः इति विषयः। तत्र पंचमी तत्पुरुषः इति पर्यन्तम् अस्माभिः चर्चितमस्ति। तत्र शतात् परे परशताः अनन्तरं सहस्रात् परे परसहस्राः इति राजदन्तादिगणे निपातनात् शतसहस्रशब्दयोः परनिपातत्वं सुरागमश्च इति पर्यन्तम् अस्माकं चर्चा जाता। इदानीं ततः अस्माभिः अग्रे गन्तव्यमस्ति। षष्ठी तत्पुरुषस्य विषये इदानीं वयं चर्चयामः। षष्ठी तत्पुरुषः सप्तमी तत्पुरुषः इति विषयद्वयम् अस्मिन् प्रकरणे अवशिष्टमस्ति। तदनन्तरं कर्मधारय समासविषये अस्माभिः चिन्तनीयमस्ति। तर्हि वयम् इदानीम् अग्रे गच्छामः। एकक्षणम्। एकक्षणम् अहं तद् स्क्रीन् एकवारं स्लैड् ओपन् करोमि। यस्, अस्माकं विषयः किञ्चित् इदानीं भवन्तः द्रष्टुं शक्नुवन्ति इति मन्ये। यदा इतः अस्माभिः अग्रे गन्तव्यमस्ति। रैट्। षष्ठी तत्पुरुष विषये किं किं वैशिष्ट्यमस्ति इति अस्माभिः द्रष्टव्यमस्ति। षष्ठी विभक्त्यन्तं सुबन्धेन समस्यते इति वयं जानीमः। तस्य नियमः अस्ति षष्ठी इति सूत्रमस्ति। षष्ठी इति सूत्रं तत्र षष्ठी इति सूत्रे षष्ट्यन्तं पदं सुबन्धेन सह समस्यते इति अस्ति। तदेव एतस्य नियमः एवमस्ति। षष्ठी इति सूत्रमस्ति। यदा उदाहरणानि वयं पूर्वमपि दृष्टवन्तः, तथापि पुनरपि एकवारम् अत्र पुनस्मारणं अत्र किमपि विशिष्टविवरणं नास्ति, कारणम् एतद् वयं जानीमः पूर्वमेव इति कृत्वा तत्र पश्यामः किं किं राज्ञः पुरुषः राजपुरुषः भवन्तः अपि पठितुं शक्नुवन्ति, चिन्ता नास्ति। भवतां मैक् आन् कर्तुं शक्नुवन्ति भवन्तः। राज्ञः पुरुषः राजपुरुषः, तदनन्तरं देवस्य पूजकः, देवपूजकः,
कृष्णस्य सखः सखा कृष्णसखः कृष्णसखः गौरवम् अर्थस्य गौरवम् अर्थगौरवम् विष्णोः विष्णोः पूः इति अस्ति तत्र पुरम् इति पूः इति तत्र एकं सूत्रम् अस्ति ऋक्पूरब्धु पथमा पथामानक्षे इति तत्र प्रत्ययान्तः विष्णोः पूः इति पुरम् इत्यर्थे पूः इति शब्दः विष्णोः पूः विष्णुपुरम् तदनन्तरं पुनः बुद्धेः मान्द्यं बुद्धिमान्द्यं राज्ञः धूः राजधुरा इति अस्ति त्रयाणां पन्थाः त्रिपथम् इति तत्र एवं तत्र रूपाणि भवन्ति इतोपि कानिचन रूपाणि सन्ति तस्मिन् विषये भवन्तः पश्यन्तु पुरुषस्य आयुः पुरुषायुषम् इति उच्यते तत्र सर्वत्र निपातनं प्रत्ययः इत्यादिकं भवति तत् वैयाकरणसिद्धान्तकौमुदी द्वारा द्रष्टव्यं भवति तत्र नियमाः सन्ति कथं भवति इति यदा आयुः इति अस्ति आयुस् इति शब्दः आयुः आयुषः इति तत्र पुनः एकः अच् प्रत्ययः भवति तर्हि पुरुषायुषम् इति रूपं भवति तत्र ब्रह्मणः वर्चः किमस्ति ब्रह्मणः वर्चः ब्रह्मवर्चसम् इति तत्र किञ्चित् मुद्रणदोषः जातः अस्ति ब्रह्मणः वर्चः ब्रह्मवर्चः ब्रह्मवर्चसम् इति अस्ति एवमस्ति अत्र राज्ञः वर्चः इति अस्ति राज्ञः वर्चः किं भवति राजवर्चसम् इति अस्ति एवम् एकक्षणम् अहं तत्र मुद्रणं करिष्यामि राज्ञः इति मुद्रणं करणीयमस्ति खलु एकक्षणम् एवं भवति एतत् राज्ञः वर्चः राज्ञवर्चसम् इति अस्ति तत्र क्षम्यतां पुनः किमस्ति इक्षूणां छाया इक्षुच्छायम् इति अस्ति पाणिनेः उपज्ञा पाणिन्युपज्ञम् उपज्ञा इति ग्रन्थः लिखितम् इत्यर्थे पाणिनेः उपज्ञा पाणिन्युपज्ञं पाणिनिना रचितः ग्रन्थः इत्यर्थः पाणिनिना प्रथमं ज्ञायमानम् इति तस्य आशयः इक्षूणां छाया इक्षुच्छायम् इति तत्र कानिचन उदाहरणानि दत्तानि सन्ति एते विषयाः पूर्वमपि चर्चिताः षष्ठी तत्पुरुषः सरलः समासः तेन इदानीम् अत्र अधिकचर्चा करणीया इति नास्ति तद् वयम् अग्रे गच्छामः तत्र अग्रिमम् अस्ति सप्तमी तत्पुरुषः इति सप्तमी तत्पुरुषविषयेपि अस्माकं नियमान् वयं पूर्वं दृष्टवन्तः नियमानाम् अभ्यासमपि वयं कृतवन्तः तत्र विशेषाः के किञ्चित् अधिकसमस्तपदानां परिचयः भवति सप्तमी विभक्त्यन्तं शौण्ड के शब्दाः शौण्ड अधि अनन्तरं धूर्त कितव प्रवीण पंडित कुशल निपुण चपल सिद्ध शुष्क पक्व बंध शब्दैः समस्यते इति तत्र सप्तमी शौण्डैः इति एकं सूत्रमस्ति सप्तमी शौण्डैः इति तत्र सूत्रमस्ति शौण्डैः इति शौण्डादिगणः तस्मिन् गणे ये शब्दाः भवन्ति तेषां शब्दानां तत्र एतेभ्यः तत्र किं वदति शौण्डादिशब्दैः सह समासः भवति सप्तम्यन्तपदानां शौण्डादिशब्दैः सह तत्र समासः भवति इति नियमः अस्ति तत्र पश्यतु एते शब्दाः विशिष्टाः तदेव तत्र गणे आगताः शब्दाः सन्ति तत्र शौण्ड अधि शौण्ड इति आरम्भः भवति तेषु तस्य गणस्य शब्दानां तस्मादेव सप्तमी शौण्डैः इति उक्तं शौण्डः अधि धूर्त कितव प्रवीण पंडित चपल सिद्ध शुष्क पक्व बन्ध शब्दैः
सप्तमी विभक्त्यन्तं पदं समस्यते इति अस्ति। उदाहरणाय एतानि उदाहरणानि भवन्ति। यदा अक्षेषु शौण्डः अक्षशौण्डः इति भवति। ईश्वरे अधि ईश्वराधीनः इति द्वितीयः विषयः अधि इत्यस्य। अक्षेषु धूर्तः अक्षधूर्तः तत्र धूर्तः इत्यर्थे। अक्षेषु कितवः अक्षकितवः यदा अक्षक्रीडायां यः समर्थः अक्षशौण्डः अपि तदेव अर्थः स एव अर्थः। वीणायां प्रवीणः वीणाप्रवीणः इति अस्ति। वेदे पंडितः वेदपंडितः तत्र पंडितशब्दः अस्ति। कुशलः इति शब्दः अस्ति तत्र। कुशलस्य उदाहरणं काव्ये कुशलः काव्यकुशलः। तत्र एकः शब्दः न आगतः। काव्ये कुशलः काव्ये कुशलः इति अस्ति तत्र काव्यकुशलः। शास्त्रेषु निपुणः शास्त्रनिपुणः। चपलशब्दस्य उदाहरणं कार्ये चपलः कार्यचपलः। काश्यां सिद्धः काशीसिद्धः। आतपे शुष्कः आतपशुष्कः। स्थाल्यां पक्वः तत्र स्थालीपक्वः इति एतानि उदाहरणानि सन्ति। सर्वं समान शब्दाः प्रसिद्धाः शब्दाः सन्ति। पुनः अपरमेकमस्ति एकः प्रयोगः सप्तम्यन्तं ध्वांक्षवाचिना समस्यते किन्तु निन्दायां गम्यमानायाम् इति अस्ति तत्र। ध्वांक्षः इति काकः इत्यर्थः। ध्वांक्षः इति काकः इत्यर्थः। अतः एकः निन्दावाचकशब्दः अस्ति। श्रुत्वा तीर्थध्वांक्षः इति कस्यचित् प्रशंसां करोति इव भासते, परन्तु अयं शब्दः निन्दावाचकः शब्दः। तत्र एवमस्ति तीर्थध्वांक्षः इति प्रयोगः। तीर्थध्वांक्षः इति प्रयोगः। तत्र तीर्थध्वांक्षः इत्यस्य मूलतः आशयः एवमस्ति। पश्यतु, यः गुरुकुलेषु यः चिरं न वसति सः इत्यर्थः। यदा पञ्चस्थानेषु गत्वा अध्ययनार्थम् आत्मानं योजयति तदनन्तरं तत् त्यक्त्वा गच्छति इति सः तादृशः तीर्थध्वांक्षः इत्युच्यते। तीर्थकाकः इव वदति। कुत्रापि स्थित्वा सम्यक् अध्ययनं न करोति इत्यर्थः। यः गुरुकुलेषु यः चिरं न वसति सः इत्यर्थः। तत्र तीर्थध्वांक्षः इति वदति। निन्दा अस्ति। तीर्थे काक इव तीर्थकाकः तदपि एवमेव अस्ति। तीर्थे काक इव तीर्थकाकः। तत्र ध्वंसवाची अस्ति खलु, सः अपि काकः इति ध्वंसपर्यायवाची शब्दः। तीर्थे काकः इति काकस्य किमस्ति? तीर्थं सः सर्वतीर्थेषु गच्छति, किञ्चित् तत्र एकनिमेषं तिष्ठति अपरत्र गच्छति इति अस्ति। तीर्थे काकः इव तीर्थकाकः इति निन्दा अस्ति। यः सम्यक् अध्ययनं न करोति इत्यर्थे, कुत्रचित् स्थित्वा शान्त्या सम्यक् अध्ययनं न करोति इत्यर्थे अयं प्रयोगः भवति। तीर्थकाकः इति तत्र निन्दा अस्ति, क्षेपः इति तस्य विषयः। एवं सप्तमी तत्पुरुषः। एतावत्पर्यन्तम् अत्र विषयद्वयमेव विशिष्टतया उक्तम्। एकं तु सप्तमी विभक्त्यन्तं शौण्डादिशब्दैः सह समस्यते इति प्रथमः विषयः। द्वितीयः विषयः सप्तम्यन्तं ध्वांक्षवाचिना समस्यते तत्र निन्दार्थे गम्यमाने इति द्वितीयः विषयः। एवं तत्र विषयद्वयं तत्र चर्चितमस्ति। एतावत् चर्चां कृत्वा इदानीं सप्तमी तत्पुरुषः इत्यस्य विषयः अत्र समाप्तः भवति। ततः वयम् अग्रे गन्तुं शक्नुमः। महोदय, एकः प्रश्नः अस्ति। The footnote underneath the pages in books, there are lots of footnotes. Is it worth spending time to understand? अहं वदामि, अहं पूर्वमेव उक्तवान्, एतानि सर्वाणि व्याकरणसूत्राणि सन्ति। यत् पूर्वं सर्व व्याकरणसूत्राणि सन्ति। भवन्तः अष्टाध्यायी मध्ये गत्वा एतत् द्रष्टुं शक्नुवन्ति। अहं सूत्राणां विवरणम् इदानीं न करिष्यामि, कारणं महान् समयः भवति तस्य पृष्ठतः। तस्मात् कारणात् एतदेकैकं सूत्रम् इति अहं स्वीकृत्य तस्य विवरणं कर्तुं गच्छामि चेत् महान् समयः भवति। आदौ एव अहम् उक्तवान्, अहं सूत्राणां विवरणं न करिष्यामि, केवलं भवन्तः द्रष्टुं शक्नुवन्ति। अष्टाध्यायी.com मध्ये गत्वा यदि एतानि सूत्राणि पश्यन्ति, तत्र यदा उदाहरणाय
यदा तीर्थ इदानीं मया उक्तं ध्वांशवाचिना समस्यते इति अस्ति। तस्य नियमः कः? एतत् एकं स्टेट्मेण्ट् अस्ति, परन्तु तस्य प्रमाणं किम्? एवमेवं भवति इत्यस्य शास्त्रे किं प्रमाणं? तस्य उत्तरमस्ति तत्र 28 ध्वांशेन क्षेपे। ध्वांशेन क्षेपे इति पाणिनीयं सूत्रम् एतस्य वाक्यस्य प्रमाणं। रैट्? अस्तु, या। इदानीम् एतत् पूर्वधनं पश्यामः। एतत् पश्यतु, यदा अत्र सिद्ध शुष्क पक्व बद्ध एतैः शब्दैः सह तत्र समासः भवति सप्तम्यन्तशब्दानाम् इत्यस्य प्रमाणं किम् अस्ति? सिद्ध शुष्क पक्व बद्धैश्च इति सूत्रम्। 27 पश्यतु, फुट्नोट् 27 सिद्ध शुष्क पक्व बद्धैश्च इति तत्र नियमः। सत्यं। यदा शौण्ड अधि धूर्त कितव प्रवीण पंडित चपल सिद्ध इत्यादि शब्दानां कथं भवति? कथं चपल पर्यन्तं कथं भवति? केन आधारेण? तत्र किं प्रमाणं? सप्तमी शौण्डैः इति सूत्रं तस्य प्रमाणम्। अस्तु अस्तु। तो सर्वत्र यत्र यत्र तत्र नंबर दत्तमस्ति तस्य सूत्रम् अतः दत्तमस्ति। अवगतम् अवगतं, धन्यवादः महोदय। 26 means सप्तमी शौण्डैः, 27 means सिद्ध शुष्क पक्व बद्धैश्च, 28 ध्वांशेन क्षेपे। एतेषां सूत्राणाम् इदानीम् अहम् अत्र विवरणम् एतदर्थं न करोमि, कारणम् अत्र महान् समयः भवति। अस्तु महोदय, अहम् अवगतं, धन्यवादः। इदानीं कर्मधारय समासः। कर्मधारय समासः, कर्मधारय समासस्य वैशिष्ट्यं भवन्तः जानन्ति। अत्र समानविभक्त्यन्तयोरेव तत्र कर्मधारय समासः भवति इति सामान्यलक्षणं। यदा तत्रापि द्विप्रकारकमस्ति, द्विप्रकारकः अस्ति। विशेषण पूर्वपदमस्ति, विशेषण उत्तरपदमस्ति, विशेषण उभयपदमस्ति, उपमान पूर्वपदमस्ति, उपमान उत्तरपदमस्ति, अवधारणा पूर्वपदमस्ति, संभावना पूर्वपदमस्ति, मध्यमपदलोपः मयूरव्यंसकाति इति कश्चन कर्मधारय समासस्य भेदाः बहवः सन्ति। सामान्य नियमान् कानिचन उदाहरणानि च वयं पूर्वं दृष्टवन्तः एतत् आरम्भसमये। अत्र विशेषतया अनन्तरम् अधिकानि उदाहरणानि च अत्र दीयन्ते। वयम् एकैकं पश्यामः। कर्मधारय समासस्यापि उदाहरणानि, प्रसिद्धानि उदाहरणानि भवन्ति। भवन्तः यदा दृष्ट्वा अवगन्तुं शक्नुवन्ति। वयं पश्यामः। तत् एवम् अस्ति। पश्यतु, विशेषणपूर्वपदः इति प्रथमं। विशेषणपूर्वपदः इति तस्य विशेषणवाची सुपन्तं विशेष्यवाचिना सुपन्देन समस्यते इति नियमः। तत्र पूर्वपदं विशेषणं भवति, उत्तरपदं विशेष्यं भवति। तर्हि एतयोर्मध्ये समासः भवति। द्वयोरपि विभक्ति समाना भवति, प्रथमा विभक्ति भवति। पश्यतु, प्रसिद्धानि उदाहरणानि सन्ति। नीलम् उत्पलं नीलोत्पलम् इति उदाहरणमस्ति। दीर्घा रज्जुः दीर्घरज्जुः इति तत्र नियमः अस्ति। तदेव तत्र उक्तमस्ति। एतस्य नियमः अस्ति, तत्पुरुषः समानाधिकरणः कर्मधारयः इति उच्यते। तत्पुरुषः समानाधिकरणः कर्मधारयः। समानाधिकरणः इत्युक्ते समानविभक्त्यन्तम् इत्यर्थः। अनन्तरं तत्र तदेव विशेषणवाची सुबन्धं विशेष्यवाचिना सुबन्धेन सह समस्यते इत्यस्य तद् एकनियमः। तस्य कृतेपि पाणिनीयं सूत्रं तत्र दत्तमस्ति। विशेषणं विशेषेण बहुलम् इति पाणिनीयं सूत्रं तत्र उदाहरणम्। अत्र एवं नीलम् उत्पलं नीलोत्पलं, दीर्घा रज्जुः दीर्घरज्जुः, उन्नतः वृक्षः उन्नतवृक्षः इति पर्यन्तम् अस्ति। उन्नतः वृक्षः उन्नतवृक्षः। अत्र सर्वत्र भवन्तः पश्यन्तु, वैशिष्ट्यं नाम पूर्वपदमस्ति तद् विशेषणमस्ति, उत्तरपदं यदस्ति तद् विशेष्यमस्ति। यदा नीलम् इति विशेषणम्, उत्पलम् इति विशेष्यं।
दीर्घ इति विशेषणं रज्जुः इति विशेष्यम् उन्नतः इति विशेषणं वृक्षः इति विशेष्यम् इति एवम् अस्ति। अतः प्रदर्शितेषु उदाहरणेषु यानि पूर्वपदानि सन्ति तानि कर्मधारये सदा पूर्वमेव प्रयोक्तव्यानि इति सन्ति। तत्र कश्चन विशेषनियमः अस्ति तद्वदति। तत्र एवं नियमः अस्ति, अतः प्रदर्शितेषु उदाहरणेषु यानि पूर्वपदानि सन्ति तानि कर्मधारये सदा पूर्वमेव प्रयोक्तव्यानि, कदापि तस्य परिवर्तनं न भवति। उदाहरणं प्रथमः वैयाकरणः इति। वैयाकरणः प्रथमः इति वा विवक्षिते प्रथमवैयाकरण इत्येव भवति, न तु वैयाकरणप्रथमः इति भवति इति अस्ति। अतः ये केऽपि शब्दाः तत्र पूर्वपदानि सन्ति ते सर्वदा पूर्वपदानि एव भवन्ति। समासे यदि तेषाम् उत्तरपदे प्रयोगः भवति इति, यदा उदाहरणं प्रथमः वैयाकरणः, वैयाकरणः प्रथमः इति उभयदापि वक्तुं शक्यते। परन्तु समासः भवति तर्हि प्रथमवैयाकरणः इत्येव भवति, वैयाकरणप्रथमः इति प्रयोगः अशुद्धः, तदा न भवति इति एवम् अन्येषामपि अस्माभिः द्रष्टव्यमस्ति। तत्र तस्य कृते नियमः एवम् अस्ति। तदर्थमेव एतदुक्तम्। तत्रापि किञ्चित् कानिचन विशेषविवरणानि टिप्पण्यां दत्तमस्ति, तद्वयं त्यजामः। एकः पुरुषः एकपुरुषः सर्वे देवाः सर्वदेवाः इति अस्ति तत्र। तदनन्तरं जरन्तः नैयायिकाः जरन्नैयायिकाः, पुराणः पुरुषः पुराणपुरुषः, सर्वं विशेषणविशेष्यं। नवाः पाठकाः नवपाठकाः, केवलाः वैयाकरणाः केवलवैयाकरणाः, पूर्वः पुरुषः पूर्वपुरुषः, अपरः मीमांसकः अपरमीमांसकः, अपरः अर्थः पश्चार्थः, अपरः अर्थः पश्चार्थः इति भवति। तत्र तत्र किञ्चित् तत्र आदेशः भवति, तत्र नियमः कश्चन भिन्नः अस्ति। तदनन्तरं पुनः कः शब्दः अस्ति, प्रथमः पुरुषः प्रथमपुरुषः इति अस्ति तत्र। चरमं भाषणं, चरमम् इति अस्ति, चरमं भाषणं चरमभाषणं, जघन्यः अन्तिमः श्लोकः इत्यर्थः। जघन्यः श्लोकः जघन्यश्लोकः, समानः मन्त्रः समानमन्त्रः, मध्यं गृहं मध्यगृहं, मध्यमः मार्गः मध्यममार्गः, वीरः पुरुषः वीरपुरुषः, सन्वैद्यः सद्वैद्यः, महान् वैयाकरणः महावैयाकरणः, उत्तमः पुरुषः उत्तमपुरुषः, उत्कृष्टः वैद्यः उत्कृष्टवैद्यः, सप्त ऋषयः सप्तर्षयः, पंच आम्राः पंचाम्राः। एतत् सर्वम् एतस्य उदाहरणानि भवन्ति। कस्य कर्मधारय समासे विशेषणपूर्वपदस्य समासाः भवन्ति इति तत्र एवम् अस्ति। तत्र पुनः वयम् अग्रे गच्छामः चेत् विशेषण उत्तरपदः इति अस्ति। विशेषणं तत् उत्तरपदरूपेण भवन्ति। तत्र किञ्चित् एवं केचन शब्दाः प्रसिद्धाः व्यावहारिकाः शब्दाः व्यवहारे भवन्ति, तस्यापि उदाहरणानि बहु प्रसिद्धानि सर्वदा श्रूयते। यदा पश्यतु, वैयाकरणः खसूचिः, वैयाकरणः निन्दार्थे अस्ति। यदा किमपि व्याकरणविषयं पृच्छति सः आकाशं दर्शयति इति वैयाकरणस्य निन्दां करोति। वैयाकरणः खसूचिः वैयाकरणखसूचिः इति अस्ति। मीमांसकस्यापि एवमेव मीमांसकस्य निन्दावाचकशब्दः क्षेपः अर्थः। अत्र मीमांसकः दुर्दुरूटः मीमांसकदुर्दुरूटः
इति प्रयोगः भवति। तत्र कुत्सितार्थः अस्ति। तत्र कुत्सितार्थे अयं प्रयोगः कुत्सितानि कुत्सनैः इति तत्र सूत्रमस्ति। कुत्सितानि कुत्सितानि कुत्सनैः इति सूत्रानुसारं तत्र एते सर्वे क्षेपार्थे निन्दार्थः शब्दः। प्रशंसावचनैश्च इति अपि नियमः अस्ति। तत्र प्रशंसायार्थमपि अत्र विशेषणोत्तरपदसमासे भवन्ति। तत्र उदाहरणाय तत्र पश्यतु पुरुषः पुरुषः प्रशस्तः पुरुषः प्रशस्तः इत्यत्र किमस्ति तत्र एवं प्रयोगः भवति पुरुषमचर्चिका इति प्रयोगः अश्वपदसमासः अस्ति। पुरुषः प्रशस्तः इति विग्रहवाक्यं परन्तु समस्तरूपमस्ति पुरुषमचर्चिका इति तत्र अस्ति विशेषनियमः। एतत् पश्यतु पंडितः प्रशस्तः पंडितः प्रशस्तः इत्यर्थे पंडितप्रकाण्डम् इति प्रयोगः अस्ति। इतोपि अस्ति गौः प्रशस्ता गोमतल्लिका इति प्रयोगः। एतदपि पश्यतु विद्वान् प्रशस्तः विद्वत्तल्लजः तत्र एवमस्ति। एतद् विशिष्टप्रयोगाः विग्रहवाक्यं भिन्नं भवति तत्र अनन्तरं संस्थरूपं भिन्नं भवति। एतद् आस्वपदविग्रह स्वभावी समासः भवति। तत्र परन्तु एते शब्दाः प्रसिद्धाः शब्दाः सन्ति। तर्हि एतस्य एतत् सर्वं विशेषण उत्तरपद केवल कर्मधारय समासे तत्र अन्तर्भूतः भवति। एतावदेव विशेषण उत्तरपदविषये वक्तव्यमस्ति। विशेषण उभयपद कर्मधारयः अपि अस्ति। विशेषण उभयपद कर्मधारयः इत्यत्र वयं जानीमः उभयमपि पदं तत्र किं भवति विशेषणं भवति। यदा उदाहरणाय पश्यतु कृतम् अकृतं कृतम् अकृतं कृताकृतम् इति प्रयोगः। तदनन्तरं कृतम् अपकृतं कृतापकृतम् इति अस्ति। पुनः भुक्तम् अभुक्तं भुक्ताभुक्तम् इति अस्ति। गतं प्रत्यागतं गतं प्रत्यागतं गतप्रत्यागतम् इति अस्ति। पीतम् अपीतं पीतापीतं यातम् अनुयातं यातानुयातम् उदितम् अनुदितम् उदितानुदितम् इति अस्ति। तत्र एतावत्पर्यन्तम् एतस्य विशेषण उभयपद इति अस्ति। तर्हि अत्र विषयत्रयम् अस्माभिः चर्चितं। कर्मधारयस्य प्रथमविषयत्रयम् अस्माभिः चर्चितं। तत्र किं किम् अस्ति विशेषण पूर्वपद कर्मधारयः विशेषण उत्तरपद कर्मधारयः तदनन्तरं पुनः विशेषण उभयपद कर्मधारयः इति एवं विषयत्रयमस्ति। तावदुक्त्वा तदनन्तरं पुनः अग्रिमः भागः अस्ति एतस्य उपमानपूर्वपदः इति एकमस्ति। तत्र पदद्वयं भवति। एकं तु उपमानं भवति अपरं तु उपमेयं भवति। पश्यतु उपमानवाची सुबन्तं सामान्यवचनैः सुबन्धैः सह समस्यते इति उक्तम्। उपमानवाची सुबन्तं तत्र किं भवति सुबन्तं सामान्यवचनैः सुबन्धैः सह समस्यते इति सामान्यवाची। यदा उदाहरणाय तत्र पश्यतु कुसुममिव कोमलं कुसुमकोमलम् इति अस्ति। कुसुममिव कोमलं कुसुमकोमलम् अर्थात् तत्र कुसुमम् इति उपमानम् अस्ति। कुसुमम् इव शब्दयोगेन वयं जानीमः कुसुमम् इति तत्र उपमानम् अस्ति। कोमलम् इति उपमेयम् अस्ति। कुसुममिव कोमलं कुसुमकोमलम् इति अस्ति।
अनन्तरं वज्रम् इव कठोरं सामान्यवचनमस्ति कठोरमिति वज्रम् इव कठोरं वज्रकठोरं शैलः इव उन्नतः शैलोन्नतः इति प्रयोगः तावदेव अस्ति प्रसिद्धमस्ति एतत् तावत् पर्याप्तं चर्चाय उपमान उत्तरपदः इति अस्ति उपमान उत्तरपदः इत्यत्र एवमस्ति तत्र कश्चन नियमः अस्ति पश्यतु उपमेयम् उपमानवचनैः व्याघ्रादिभिः समस्यते इति उक्तम् उपमेयम् उपमानवचनैः व्याघ्रादिभिः व्याघ्रादिशब्दाः भवन्ति तत्र उपमितं व्याघ्रादिभिः सामान्यप्रयोगे इति अस्ति तत्र व्याघ्रः सिंहः वृक्षः ऋषभः हस्ती पुण्डरीकः बलाहकः इति व्याघ्रादिगणः तत्र ये शब्दाः भवन्ति तैः सह समस्यते इति उपमितं व्याघ्रादिभिः सामान्यप्रयोगे इति पाणिनीयं सूत्रम् उपमितं व्याघ्रादिभिः सामान्यप्रयोगे इति पाणिनीयं सूत्रं तत्र व्याघ्रादिगणः अस्ति तस्मिन् गणे ये के शब्दाः भवन्ति तैः सह समासः तत्र सन्ति शब्दाः व्याघ्रः सिंहः वृक्षः ऋषभः हस्ती पुण्डरीकः बलाहकः इति एते शब्दाः व्याघ्रादि शब्दाः तत्र उक्तमस्ति किन्तु साधारणधर्मस्य प्रयोगः न करणीयः अत्र इव इति शब्दस्य प्रयोगः न भवति साक्षात् न भवति यदा यदा तत्र अस्ति किन्तु साधारणधर्मस्य प्रयोगः न करणीयः यदा पश्यतु पुरुषः व्याघ्रः इव पुरुषव्याघ्रः इति समासः भवति यदा पुरुषः व्याघ्रः इव शूरः इति वक्तुमिष्यते तदा पुरुषव्याघ्रः शूरः इति पुरुषव्याघ्रपदयोः समासः न करणीयः शूरः इति साधारणधर्मस्य प्रयोगात् इति अस्ति तत्र एवमस्ति तत्र कश्चन विशेषनियमः अस्ति तत्र यदा साधारणधर्मस्य प्रयोगः न करणीयः इति उक्तं पुरुषः व्याघ्रः इव इत्यत्र पुरुषव्याघ्रः इति समासः तु भवति परन्तु यदा पुरुषः व्याघ्रः इव शूरः इति साधारणधर्मस्य प्रयोगः वक्तुमिष्यते तदा पुरुषव्याघ्रः शूरः इति पुरुषव्याघ्रपतयोः समासः न करणीयः इति अस्ति तत्र शूर इति साधारणधर्मस्य प्रयोगात् कारण इव शूरः इति साधारणधर्मः तत्र प्रयुक्तः तस्मात् तत्र कश्चन विशिष्टः नियमः तत्र महत्वपूर्णम् इदानीम् अस्माकं कृते नास्ति वयं तु उपमान उत्तरपदमेव तत्रैव वयं वदामः तदपि अधिकशब्दानाम् अस्माकं प्रयोगे तत्र नास्ति यदा पश्यतु अत्र पुरुषः सिंहः इव पुरुषसिंहः पुरुषः ऋषभः इव पुरुषर्षभः पंडितः पुण्डरीकः इव पंडितपुण्डरीकः मुखं पद्मम् इव मुखपद्मम् मुखं कमलम् इव मुखकमलम् करः किसलयम् इव करकिसलयम् पुरुषः नागः इव पुरुषनागः तत्र इतोपि कपिः कुञ्जरः इव कपिकुञ्जरः इत्यपि एकम् उदाहरणं पुस्तके दत्तमस्ति अस्तु नाम तावत्पर्यन्तम् एतस्य उपमान पूर्वपदस्य अनन्तरम् उपमान उत्तरपदस्य उदाहरणम् अस्ति तर्हि विशेषण पूर्वपदं विशेषण उत्तरपदं विशेषण उभयपदम् अनन्तरम् उपमान पूर्वपदम् अनन्तरम् उपमान उत्तरपदम् इति तत्र विषयाः समाप्ताः अवधारणा पूर्वपदः कर्मधारयः अवधारणा पूर्वपदः कर्मधारयः इत्यस्य एतस्य महत्त्वं नाम तत्र एकं विशेषम् पश्यतु विशेषणं विशेषेण समस्यते अवधारणार्थं द्योतयितुं विग्रहवाक्ये किं भवति विशेषणात् परम् एवकारः प्रयुज्यते यदा एव
इति प्रयोगः भवति तत्र एव इति चेत् एव इति अवधारणं दर्शयति यदा सप्तपदार्थाः एव इत्यादि वयं पश्यामः सत्यमेव जयते तत्र एव इति अवधारणं सत्यमेव जयते न तु असत्यम् इत्यर्थः तदेव अवधारणा इति अवधारणावाचकशब्दः अस्ति एव इति अव्ययम् अवधारणार्थं दर्शयति यदा पश्यतु अत्र विद्या एव धनं विद्याधनं गुरुः एव देवः गुरुदेवः तपः एव धनं तपोधनं वेदः एव सम्पत् वेदसम्पत् एवमस्ति एतानि उदाहरणानि सन्ति विद्या एव धनं विद्याधनं तदनन्तरं गुरुः एव देवः गुरुदेवः अनन्तरं तपः एव धनं तपोधनं अनन्तरं वेदः एव सम्पत् वेदसम्पत् इति एतानि उदाहरणानि सन्ति अनन्तरम् अग्रे गच्छामः वयं संभावनापूर्वपदमिति एकमस्ति संभावनापूर्वपदमिति तदपि विशेषणं विशेषेण समस्यते इति अस्ति संभावनापूर्वपदः विशेषणं विशेषेण समस्यते अत्र किं भवति विशेषणं संज्ञाशब्दः भवति विशेषणं संज्ञाशब्दः भवति अनन्तरं विग्रहवाक्ये विशेषणात् परम् इति पदं प्रयुज्यते अत्र एतत् सर्वं एतत् एकैकसमासस्य विग्रहवाक्यं कर्तुं सुलभः भवति विग्रहवाक्यं दृष्ट्वा वयं समासः कः इति अवगन्तुमपि सरलं भवति तत्र एवमस्ति पश्यतु पुनरपि एकवारं नियमान् पश्यतु विशेषणं विशेषेण समस्यते अनन्तरम् अत्र विशेषणं संज्ञाशब्दः भवति विग्रहवाक्ये विशेषणात् परम् इति पदं प्रयुज्यते उदाहरणं पश्यतु अयोध्या इति नगरी अयोध्या नगरी इत्युक्ते अयोध्या इत्याख्या नगरी इत्यर्थः अयोध्या नगरी इति शब्दः अत्र विशेषणपदमस्ति अयोध्या तस्मात् परम् इति शब्दस्य प्रयोगः कृतः पश्यतु कैलासाद्रिः कैलासाद्रिः इत्यस्य कथं विग्रहवाक्यं करणीयम् इति चेत् कैलासः इति अद्रिः कैलासाद्रिः आम्रः इति वृक्षः आम्रवृक्षः हिमालयः इति पर्वतः हिमालयपर्वतः दशरथः इति राजा दशरथराजः इति एतस्य उदाहरणानि तत्र सर्वत्र इति सर्वत्र विशेषणम् अयोध्या कैलासः आम्रः हिमालयः दशरथः इत्यादि विशेषणानि सर्वेभ्यः शब्देभ्यः परं तत्र इति पदं प्रयुज्यते तर्हि एवं संभावना पूर्वपदः कर्मधारयः इतोपि तत्र अस्ति एक विशिष्टकर्मधारयसमासः मध्यमपदलोभी इति भवति तत्र पदत्रयं भवति 1 2 3 इति यद् मध्ये भवति 2 तस्य लोपः भवति मध्यमपदलोपः भवति समासस्य नियमः समानः विशेषणं विशेषेण समस्यते किन्तु अत्र विशेषणं विग्रहावस्थायां सदा समस्तं पदं भवति विशेषणं समस्तं पदं भवति विशेषणीभूते समस्तपदे यद् उत्तरपदं तस्य उत्तरपदस्य लोपः भवति मध्यमपदलोपव्यवहारस्तु इत्थं विग्रहावस्थायां तु पदत्रयं भवति तदेव उक्तवान् 1 2 3 इति पदत्रयं भवति यथा शाकप्रियः पार्थिवः शाकप्रियः पार्थिवः अत्र पदत्रयं शाकः प्रियः पार्थिवः इति शाकः प्रियः पार्थिवः इति तत्र किं मध्यमपदं किमस्ति प्रिय इति मध्यमपदमस्ति तस्य मध्यमपदस्य लोपः भवति तर्हि शाकप्रियः पार्थिवः शाकपार्थिवः इति भवति अत्र मध्ये स्थितस्य प्रियशब्दस्य लोपः अतः
मध्यमपदलोपः समासः इति व्यवहारः भवति। एकं वार्तिकमस्ति, तेन वार्तिकेन अयं नियमः शाकपार्थिवादीनां सिद्धये उत्तरपद शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्य उपसंख्यानम् इति तत्र व्यवहारः भवति। तेन नियमेन अयं समासः भवति, मध्यमपदलोपः समासः इति तस्य व्यवहारः। उदाहरणानि वयं पश्यामः। यदा पश्यतु, शाकप्रियः पार्थिवः शाकपार्थिवः, देवपूजकः ब्राह्मणः देवब्राह्मणः एवमस्ति। देवपूजकः इति पूजकशब्दस्य लोपः, पूजकशब्दः मध्यमपदः पदं, तस्य लोपः भवति। देवपूजकः ब्राह्मणः देवब्राह्मणः इति अस्ति। 2+20 तत्र अधिकशब्दस्य लोपः। 16 संख्याकाः पदार्थाः, तत्र 16 पदार्थाः इति भवन्ति, 16 संख्याकाः इति न भवन्ति तत्र। पुनः 2+100 2×100 200, अनन्तरं 2+10 12, अनन्तरं 2+100 200 इत्यत्र सर्वत्र भवन्तः जानन्ति, तत्र सर्वत्र एवं भवति। यद् मध्ये यत् पदमस्ति तस्य लोपः भवति इति मध्यमपदलोपः इति अस्ति। तत्र अस्मिन् गणे अन्तिममस्ति मयूरव्यंसकादि इति अस्ति। मयूरव्यंसकादिगणः इति तद् समासविधायकेन सामान्यनियमेन यत् सिद्धं न भवति तत् मयूरव्यंसकादिगणे पठितम्। इत्युक्ते इदानीं यानि लक्षणानि उक्तानि तेषु लक्षणेषु यदि अन्तर्भवितुं न शक्यते तादृशं न अन्तर्भवति तादृशम्। अर्थात् समासविधायकेन सामान्यनियमेन यत् सिद्धं न भवति, अर्थात् पूर्वोक्तनियमेषु न भवति परन्तु समासः अस्ति, तद् मयूरव्यंसकादिगणे पठितम् इति एकः गणः कृतः। तस्य आशयः एवमस्ति, पश्यतु, अविहितलक्षणः तत्पुरुषः मयूरव्यंसकादिषु द्रष्टव्यः इति काशिकायाम् उक्तम्। अभिहितम् अर्थात् विहितलक्षणः तत्पुरुषः सर्वत्र दृश्यते, अर्थात् यानि लक्षणानि पूर्वम् उक्तानि तानि तेषां समस्या नास्ति। परन्तु यत्र अविहितलक्षणः भवति, तद् लक्षणं विहितं नास्ति, तादृशः तत्पुरुषः अपि भवति। तत्सर्वं मिलित्वा एकः गणः मयूरव्यंसकादि इति गणः अस्ति। तत्र प्रथमशब्दः मयूरव्यंसकः इति अस्ति। तत्र एवम् एकः प्रयोगः अस्ति, मयूरव्यंसकः अपि यदा तत्र एवं मयूरः व्यंसकः मयूरव्यंसकः उदकम् अवाक् उच्चावचं निश्चितं प्रचितं निश्चप्रचं नास्ति किञ्चन यस्य सः इति अकिञ्चनः। एतेषां विशेषनियमः नास्ति, तर्हि एतत् सर्वम् एकगणः तत्र अन्तर्भवति। नास्ति कुतो भयं यस्य सः अकुतो भयः। दृष्ट्वा बहुव्रीहिसमासः इव भासते परन्तु बहुव्रीहिः न अन्तर्भवति। अन्यो राजा किं भवति? अन्यो राजा इत्यस्य राजान्तरम् अश्नीत पिबद इत्येवं सततं यत्र विधीयते सा अश्नीत पिबद। यदा अश्नीत पिबद इति यदा पार्टी इत्यादिकं भवति खलु तस्यैव अश्नीत पिबद इति उच्यते। भोजनस्थानम् इति अर्थः तत्र। यत्र अश्नीत पिबद इत्येवं सततं यत्र विधीयते, विवाहस्थानादिकं भवति तत्र भोजनशाला भवति विवाहादिस्थानेषु, तस्य अश्नीत पिबद इति उच्यते। तत्र क्रियापदं नास्ति, नामरूपम् अस्ति, तत् अश्नीत पिबद इति।
पचत भृजत इत्येवं सततं यत्र अभिधीयते पचत भृजत किचन यत्र पचत भृजत इति सततं यत्र अभिधीयते सा खादत मोदत इत्येवं सततं यत्र अभिधीयते तद् किं भवति यत्र अभिधीयते सा खादत मोदत यत्र होटेल इत्यादिषु खादत मोदत इति यत्र अभिधीयते जहिजोडः इति प्रयोगः अस्ति तदपि किञ्चित् युक्तसम्बन्धी अस्ति जहिजोडम् इति आभिक्ष्ण्येन यः आह सः जहिजोडः इति अस्ति जहिजोडः इत्यपि प्रयोगः अस्ति कुत्रापि एतस्य प्रयोगः दृष्टः इदानीं सद्यः न स्मरामि एकक्षणम् अस्तु एतावत् पर्यन्तं तस्य विवरणमस्ति किञ्चिदेव इति चिन्मात्रम् इति अस्ति एतावत् कर्मधारय समासस्य विवरणानि सन्ति इत्यर्थः एतावत् पर्यन्तं कर्मधारय समासः भवति इदानीमपि वयं तत्पुरुषसमासे एव वयं स्मः तत्र तत्पुरुषसमासस्य अग्रिमः कश्चन भेदः अस्ति द्विगुसमासः द्विगु अपि द्वित्रिभेदाः सन्ति तद्धितार्थद्विगुः इति अस्ति उत्तरपदद्विगुः इति अस्ति समाहारद्विगुः इत्यपि अस्ति तर्हि तावत्पर्यन्तं त्रिप्रकारकद्विगुसमासाः तत्र पुनः भवन्ति यदा तत्र सामान्यनियमः एषः संख्यावाचकं सुबन्तेन सह समस्यते तत्र एवमस्ति केषु केषु विषयेषु इति भवति तद्धितार्थविषये उत्तरपदे परतः समाहारे वाच्येव तद्धितार्थ उत्तरपद समाहारे च इति सूत्रमस्ति तस्य कृते तद्धितार्थ उत्तरपद समाहारे च इति तत्र सूत्रं तत्र एवं त्रिधा भवन्ति तद्धितार्थविषये उत्तरपदे परतः समाहारे वाच्ये च द्विगुसमासः भवति अतः द्विगुसमासः त्रिधा भवति इति अस्ति तदा प्रथममस्ति तद्धितार्थद्विगुः इति अस्ति द्वितीयमस्ति उत्तरपदपरद्विगुः इति अस्ति तदनन्तरं तृतीयमस्ति समाहारद्विगुः च तर्हि एवं त्रिधा एतस्य भेदः तद्धितार्थद्विगुः उत्तरपदद्विगुः समाहारद्विगुः च इति प्रथमं तद्धितार्थद्विगुः इति पश्यामः यदा उदाहरणाय पश्यतु तत्र तद्धितार्थः अस्ति अपत्यम् इत्यर्थे तत्र षण्णां मातॄणाम् अपत्यं तत्र संख्या अपि अस्ति तद्धितार्थः अपि अस्ति षण्णाम् इति संख्यावाचकत्वम् अनन्तरं पुनः अपत्यम् इति तद्धितार्थः तर्हि तादृशसन्दर्भे षण्णां मातॄणाम् अपत्यं षण्मातुरः इति एकम् उदाहरणं द्वयोः मात्रोः अपत्यं द्वैमातुरः इति अस्ति अत्रापि अत्र संस्कृतः इति शब्दः तत्र अस्ति एतत् तद्धितार्थे अस्ति पञ्चसु कपालेषु संस्कृतः यज्ञे यत् स्थापयति पुरोडाशः इत्युच्यते यज्ञे हविर्रूपेण यत् स्थापयति तत् पुरोडाशः इत्युच्यते तत्र नियमः पञ्चसु कपालेषु संस्कृतः पुरोडाशः पञ्चकपालः इत्युच्यते तत्र संस्कृत शब्द संस्कृतार्थे तद्धितप्रत्ययः भवति तदेव पञ्चसु कपालेषु संस्कृतः पञ्चकपालः पुरोडाशः इति उत्तरपदद्विगुः तत्र पश्यतु उत्तरपदम् एवमस्ति पञ्च गावः धनं यस्य सः इति धनमिति उत्तरपदमस्ति पञ्च गावः धनं यस्य सः इति पञ्चगव धनः इति अस्ति पुनः दशगावः धनं यस्य सः दशगवधनः
इति अस्ति। द्वे अहनी प्रिये यस्य सः द्वन्द्वः प्रियः, दिनद्वयं यस्य कृते बहु रोचते। द्वे अहनी प्रिये यस्य सः द्वन्द्वः प्रियः, पञ्च सखायः प्रियाः यस्य सः पञ्चसख प्रियः इति। एतत् सर्वम् उत्तरपद द्विगुः इति उच्यते। समाहारद्विगुः इति अस्ति। समाहारद्विगुः इति समाहारमर्थं तत्र दर्शयति। यदा उदाहरणं पञ्चानां गवां समाहारः पञ्चगवम्, तदनन्तरं पञ्चानां पात्राणां समाहारः पञ्चपात्रम्, त्रयाणां भुवनानां समाहारः त्रिभुवनम्, चतुर्णां युगानां समाहारः चतुर्युगम्, सप्तानाम् अह्नां समाहारः सप्ताहः, द्वयोः अह्नोः समाहारः तत्र किमस्ति द्व्यहः, तिस्राणां रात्रीणां समाहारः त्रिरात्रम्, पञ्चानां रात्रीणां समाहारः पञ्चरात्रम्, नवानां रात्रीणां समाहारः नवरात्रम्, त्रयाणां लोकानां समाहारः त्रिलोकी, पञ्चानां वटानां समाहारः पञ्चवटी इति अस्ति। तदनन्तरं नै समासः इति, एतदपि तत्पुरुषे एव अस्ति, तत्पुरुषस्यैव भेदः। नै समासः इति भवन्तः जानन्ति, एतत् नै न सुबन्धेन समस्यते। एकवारं तदपि पश्यामः। न सन्देहः असन्देहः, न विघ्नः अविघ्नः, न विवादः अविवादः, न पटुः अपटुः, न उपलब्धिः अनुपलब्धिः, तदनन्तरं तत्र न पन्थाः अपन्थाः अथवा अबधम् इति अस्ति। तत्रापि अपरः कश्चन भेदः अस्ति, न अश्वः अनश्वः। यदि तत्र यद् द्वितीयं पदम् अस्ति तद् स्वरेण आरम्भः भवति, तत्र एकः नुडागमः भवति, तर्हि न अश्वः नाश्वः इति न भवति, अनश्वः इति भवति। आश्वः इति न आगमनम् अनागमनम्। एतस्मिन् विषये वयं समासस्य आरम्भे चर्चां कृतवन्तः। अविघ्नवस्तु इति अस्ति, तत्र कथमस्ति इति वदति, अविघ्नवस्तु इत्यादौ विघ्नानाम् अभावः इति विग्रहः, अर्थाभावे अव्ययीभावसमासोऽयम् इति। अर्थाभावः इति तत्र नियमानुसारं तत्र अव्ययीभावसमासः अस्ति। अविघ्नवस्तु इति एतत् नास्ति, नै तत्पुरुषः नास्ति। कुसमासः इति कश्चन समासः। कुसमासः इत्यत्र किं भवति, तत्र कु शब्दः सुबन्धेन नित्यं समस्यते, अतः अश्वपदविग्रहः नित्यसमासः अस्ति। यदा उदाहरणं कुत्सितः पुरुषः कुपुरुषः, कुत्सितः पुरुषः कुपुरुषः अथवा कापुरुषः, कुत्सितम् अन्नं कदन्नम् इति प्रयोगः, कद इति आदेशः भवति। तत्र कुत्सितम् अन्नं कदन्नम् इति कु इत्यस्य स्थाने कद इति आदेशः। कुत्सितः अश्वः कदश्वः इति अस्ति। तर्हि एवम् एतेषां प्रयोगः एवं एते कुसमासः इति उच्यते। एतत् सर्वं तत्पुरुषभेदः। तत्पुरुषः बहु दीर्घः विषयः। यदा तत्र पश्यतु गतिसमासः इति अस्ति। गतिसंज्ञकाः शब्दाः, गतिसंज्ञकाः शब्दाः तत्र कुगतिप्रादयः इति तत्र नियमः। गतिसंज्ञायुक्तं शब्दान्तरेण नित्यं समस्यते। गतिः नाम काचन संज्ञा। केषाञ्चित् शब्दानां पाणिनिना गतिसंज्ञा विहिता। गतिसंज्ञाविधायकानि सूत्राणि बहूनि सन्ति इति, तत्र भिन्न सूत्राणि सन्ति तत्र, अतः अत्र तानि न उल्लिख्यन्ते। गतिसमासे सर्वमपि पूर्वपदं गतिसंज्ञकम् इति ज्ञेयम्। गतिसमासोऽयं नित्यः।
अतः अश्वपदविग्रहः प्रदर्शनीयः। तत्र एवं नियमाः भवन्ति एतस्य। कारण गतिसंज्ञाविधायकसूत्राणि अधिकं भवति इति कृत्वा गतिश्च इति सूत्रमपि अस्ति। तत्र भवन्तः जानन्ति तद् यदा विभक्त्यर्थप्रकरणम् इत्यादिकं वयं पठितवन्तः तत्रापि एते नियमाः आगताः सन्ति। पश्यतु, अङ्गीकारं कृत्वा इति ऊरीकृत्य इति तत्र प्रयोगः। पूर्वपदं गतिसंज्ञं भवति। तत्र ऊरीकृत्य इति अस्ति। गतिसमासे सर्वमपि पूर्वपदं। तत्र ऊरी इति गतिसंज्ञकः शब्दः भवति, गतिसंज्ञकः भवति। यदा अङ्गीकारं कृत्वा इति ऊरीकृत्य उररीकृत्य इत्यादि अङ्गीकारं कृत्वा उररीकृत्य अपि प्रयोगः अस्ति। अशुक्लं शुक्लं कृत्वा इति शुक्लीकृत्य इति प्रयोगः। यत् शुक्लं नास्ति तत् शुक्लं कृत्वा इति शुक्लीकृत्य। तत्र शुक्लीकृत्य इत्यत्र पूर्वपदं शुक्ली इति गतिसंज्ञकः। पुरस्कारं कृत्वा इत्यर्थे अलङ्कृत्य इति प्रयोगः। तिरोधानं प्राप्य इत्यत्र हस्तं गत्य इति प्रयोगः। जीविकामिव कृत्वा जीविकामिव अवश्यं कृत्वा इत्यर्थः। उपनिषदमिव कृत्वा उपनिषत् कृत्य उपनिषमिव रहसि ग्राह्यत्वेन कृतम् इत्यर्थः। तत्र एवम् अन्यानि उदाहरणानि तत्र बहूनि दत्तानि सन्ति। अहं तावत् पूर्णं न स्वीकृतवान्। तत्र यावत् आवश्यकं तत्र पटपटा इति शब्दं कृत्वा इति पटपटा कृत्य इति प्रयोगः अस्ति। तिरस्कृत्वा इति तिरस्कृत्य इति अस्ति। तत्र घाट् इति शब्दं कृत्वा घाट् कृत्य इति एकः प्रयोगः। उपाजे कृत्वा उपाजी कृत्वा आदरं कृत्वा इति प्रयोगः। आदरं कृत्वा इत्यस्य सत्कृत्य इति समस्तपदं। तत्र उपाजे कृत्वा इति अस्ति। उपाजे कृत्वा इत्युक्ते दुर्बलस्य बलमादाय इत्यर्थः। साक्षात्कृत्य इति प्रयोगः। अप्रत्यक्षं प्रत्यक्षं कृत्वा इत्यर्थः। अभिलाषातिशयं निहत्य इति मनोहत्य इति एकः प्रयोगः अस्ति। तिरोधानं प्राप्य मनसि कृत्य निश्चित्य इत्यर्थः। एवं उरसि कृत्य इति समासः अभ्युपगम्य इत्यर्थः। एवं बहवः शब्दाः तत्र सन्ति गतिसमासस्य उदाहरणानि। तानि भवन्तः द्रष्टुं शक्नुवन्ति। कुत्रचित् वाक्येषु वयं द्रष्टुं शक्नुमः, प्रयोगेषु ग्रन्थेषु। तदा वयम् अस्माभिः अवगन्तव्यम् एतस्य एवं प्रयोगः भवति, एवम् एते समासाः भवन्ति इति गतिसमासः तावत्पर्यन्तं वक्तव्यमस्ति। इतः परं प्रातिसमासः इति अस्ति, परन्तु इदानीं समयः जातः। तस्मात् प्रातिसमासः इति वयम् एतं विषयं वयम् अग्रिमसप्ताहे वयं पश्यामः। तत्र प्रातिसमासः अपि अस्ति, उपपदसमासः अपि अस्ति तत्पुरुषसमासे। तदनन्तरं बहुव्रीहि आरम्भः भवति। एतावदेव अद्यतनविषयः। वयं शान्तिमन्त्रेण अहं वदामि किम्? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। अस्तु, धन्यवादः महोदय। धन्यवादः।